कर्मनिकलं येन सोत्थितं तस्मै समस्तवेदार्थवदेवगणधे नमः श्रीजित्मनिधिपूर्णं शास्त्रकल्लोलसङ्कुलं वृक्षपद्यदगं सद्धं वन्दे श्रीविघ्नोर्नवं शुक्लाम्बरधरं विष्णुं दशिवर्णं चतुर्भुजं प्रसन्नादनं जाये सर्वविघ्नोपशान्तये यच्छोद्धरितवक्त्राद्या पारिषद्या पुरस्सदं विघ्नं निघ्नेसगतं वृक्षक्षेणदवास्ये ओम श्री गोविंद गोविंद गोविंदः अत्र श्री भवतो महापुरुषस्य महाविष्णुराज्ञः प्रवर्तमानस्य अद्य ब्रह्मणः दिदेवरात्रे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमे पादे जाम्बद्वीपे भारतवर्षे भरतखण्डे शकाब्देः मेरोः दक्षिणे पार्श्वे गोदावर्यायां तोण्डेरीमण्डले आग्नेयकोणे अस्मिन् वर्तमाने विवगारिके सौरचान्द्रमानेन पूर्वाषट्संवत्सराणां मध्ये चित्रभानुनाम संवत्सरे उत्तरायणे हेमंत ऋतौ मकरमासे कृष्णपक्षे अमावास्यायां शुभतिथौ वासरः वासरस्तुः स्थिरवासरयुक्तायां श्रवणनक्षत्रयुक्तायाम् अस्यां शुभनक्षत्र शुभयोग शुभकरणेः पुङ्गुणविजयं विशिष्टायाम् अस्याम् अमावास्यां शुभतिथौ श्रीभगवदाज्ञा भवत्यैकरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूमनीलासमेतस्य श्रीमतिकलाण्डकोटिब्रह्माण्डनायकस्य एतत् ग्रामनिवासिनः श्रीलक्ष्मीनारायणस्वामिनः पञ्चकलशस्थपनकर्माङ्कं स्थपनशुद्ध्यर्थं द्रव्यशुद्ध्यर्थं मण्डपशुद्ध्यर्थं बिम्बशुद्ध्यर्थं सर्वोपकृतशुद्ध्यर्थं शुद्ध्यर्थपुण्याः वाचनं च करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्षेणाराधनं करगाराधनं च करिष्ये ओम नमो नारायणाय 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 ओम नमो नारायणाय